वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः भवद्भ्यः हार्दं स्वागतं समर्पयामः। लघुशब्देन्दुशेखरे स्त्रीप्रत्ययप्रकरणम् अव्ययीभावप्रकरणञ्च समाश्रित्य दशमं पत्रं प्रवर्तते। अद्य स्त्रीप्रत्ययप्रकरणे उगितश्च इति सूत्रार्थविचारः इत्यंशम् अधिकृत्य पाठः भविष्यति। अस्य पाठस्य मुख्याः अंशाः भवन्ति यथा प्रस्तावना, उपोद्घातः, उगितश्च इति सूत्रस्य लघु व्याख्यानम्, अत्र शेखरकाराणाम् आशयः, एवं महाभाष्यकाराणाम् आशयः, परिभाषाद्वयस्य प्रत्ययविधिविषयकत्वं नाम ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति परिभाषा, व्यपदेशवद्भावो प्रातिपदिकेन इति परिभाषा इति परिभाषाद्वयमपि प्रत्ययविधिविषयकमेव इति निरूपणम्। एन्ते पाठस्य सारः इत्येते अंशाः अत्र मुख्यतया प्रस्तोष्यन्ते। अतीतः पाठः शूद्राचा महत्पूर्वा जातिः इति वार्तिकं समाश्रित्य प्रवृत्तः। तस्मिन् पाठे गौणमुख्योर्मुख्ये कार्यसम्प्रतीति न्यायं समाश्रित्य कश्चन आक्षेपः कृतः, किन्तु सः न्यायः अत्र न प्रवर्तते इति समाधानमुक्तम्। तदनन्तरम् अमहत्पूर्व इति यः अंशः वर्तते तदंशस्य अर्थविवरणम्। शूद्रशब्दे जातेरस्त्रीविषयादयोपधात् इति सूत्रेण प्राप्तस्य ङीषः वारणं क्रियते इत्यंशः। वार्तिके अमहत्पूर्वग्रहणेन तदन्तविधिर्ज्ञाप्यते इति प्रतिपादनम्। एवम् अजादिः आकृतिगणः इत्यत्र पतञ्जलिभाष्यं भगवत्पादशङ्कराणां भाष्यञ्च अत्र प्रमाणतया प्रदर्शितम्। अन्ते पाठस्य सारः इत्येते अंशाः चर्चिताः अतीते पाठे। अस्मिन् पाठे उगितश्च इति सूत्रस्य लघु व्याख्यानम्, अत्र काशिकावृत्तिकाराणां न्यासकाराणाञ्च आशयप्रदर्शनं, लघुशब्देन्दुशेखररीत्या सूत्रार्थप्रतिपादनं, व्यपदेशवद्भावो अप्रातिपदिकेन ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति परिभाषाद्वयस्य प्रसङ्गः, ततः निर्यवमति इत्यत्र ङीप् प्रत्ययः न प्राप्नोति इति शङ्का, तस्य शङ्कायाः परिहारः, तदनु उखास्रत् इत्यादौ ङीप् प्रत्ययस्य वारणम्, अन्ते पाठस्य सारः इत्येते अंशाः अत्र प्रस्तोष्यन्ते। आदौ उगितश्च इति सूत्रस्य लघु व्याख्यानं किञ्चिदिव क्रियते। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे षोडशं सूत्रमिदम् उगितश्च इति। उगितः च इति पदविभागः द्विपदं सूत्रमिदम्। अत्र ञाप्रातिपदिकात् इति सूत्रं, स्त्रियाम् इति च सूत्रम् अधिक्रियते। उगितः इत्यत्र उकु इत् यस्मिन् तत् उगित् इत्येवं रीत्या बहुव्रीहि समासः। अत्र उर्ण्येभ्यो ङीप् इति सूत्रात् ङीप् इति पदम् अनुवर्तते, तथा च उगिदन्तात् प्रातिपदिकात् ङीप् प्रत्ययः प्रवर्तते इति सूत्रार्थः। उदाहरणं भवन्ति पचन्ति। कथमत्र इत्युक्ते भू इति धातुः, तस्मात् धातोः वर्तमाने लट् इति लट् लकारः,
तस्य स्थाने लटश्चदृशान् च वप्रथमा समानाधिकरणीति सूत्रेण शतृ आदेशः तत्र ऋकारशकारयोः रणबन्धलोपे भू अत् तिंशित् सार्वधातुकमिति सूत्रानुसारेण शतृ इत्यस्य सार्वधातुक संज्ञा तेन कर्तरि शप् कर्तृर्थे सार्वधातुके वरे धातोः शप् स्यात् इति शप् विकरणः भू अ अत् अत्र सार्वधातुकार्धसूत्रेण ऊकारस्य गुणः ओकारः एचोयसूत्रेण अवादेशश्च प्रवर्तते तथा च भव अ अत् नम भव अत् अधोगणे सूत्रेण परोपकृते भवत् इति वर्तते शप् शनोर्नित्यम् इति सूत्रेण अत्र नुम् आगमः क्रियते भवन्त् इति जातम् इदानीं प्रकृतसूत्रस्य प्रसङ्गः अत्र लटः स्थाने शतृ इत्यादेशः प्रवृत्तः शतृ इत्यत्र ऋकारस्य संज्ञा ऋ भवति उक् एतावत् उक् इत्तु यस्मिन् युक्ते भवन्त् इत्यत्र उगित्वं वर्तते अतः सूत्रनिङि प्रत्यये कृते भवन्ति एवमेव पचन्ति इत्यत्र एवं स्थिते उखायाः स्रंसते इत्यस्मिन् अर्थे उखा इत्युपपदपूर्वकात् स्रंसु अवस्रंसने इत्यस्मात् धातोः क्विप् च इति सूत्रेण क्विप् प्रत्ययः स च सर्वलोपी अनिदिताम् अलोपधायाक इति सूत्रेण नकारस्य लोपः क्रियते तथा च किं जातम् उकास्रस् इति जातम् अत्र प्रश्नः स्रंसु इति उगित् भवति किल यथा भवन्ति पचन्ति इत्यत्र उगित्वमादाय ङी प्रत्ययः उक्तः उकास्रस् इत्यत्र स्रंसधातोः उकारस्य समये उगित्वमादाय तत्र ङी प्रत्ययः कुतो न भवति इति प्रश्नः समाधानमुच्यते धातोश्चेत् उगित्कार्यं तर्हि ऐञ्चतेरेव इति नियमः तत्र वर्तते उगित्कार्यम् इत्युक्ते उगित्वं निमित्तत्वेन आदाय यत् कार्यम् उक्तं शास्त्रे तत्कार्यं यदि धातोः इष्टः तर्हि ऐञ्च धातोरेव भवति इति नियमः अतः अत्र ऐञ्च धातुर्नास्ति स्रंस धातुः वर्तते तेन अत्र ङी प्रत्ययः नास्ति यदा नास्ति उकास्रस् इति वर्तते विशिष्टात् सुप्रत्यये उकास्रस् स हल्ङ्याभ्यो दीर्घः सुदिस्य प्रक्तमलिति सूत्रेण सु इत्यस्य लोपे वसु स्रंसु द्वं स्वर्णहां दः इति सूत्रेण दकारः तस्य दकारस्य सकारस्य स्थाने दकारः तस्य दकारस्य स्थाने वावसाने सूत्रेण विकल्पेन चर्त्वम् अतः उकास्रत् उकास्रद् इत्येव तत्र भवति नात्र उगित्वमादाय ङेवः प्रसङ्गः इति एवं स्थिते पूर्वं नियमः कथं कृतः इत्युक्ते धातोश्चेत् उगित्कार्यं तर्हि ऐञ्चतेरेव इत्युक्तम् ऐञ्च धातोस्तु यथा प्रा उपसर्गपूर्वक अञ्च धातुः पूर्वोक्ता प्रक्रिया तत्र नलोपः भवति प्र अच् प्राच् अत्र ऐञ्च धातु वर्तते हेतोः अत्र तु प्रकृतसूत्रेण ङी प्रत्ययः भवति प्राची एवमेव प्रति उपसर्गपूर्वकात् अञ्च धातोः नलोपे सति प्रतीची उगित् ङीपि सति प्रतीची इत्येवं रीत्या रूपं भवति इति एतावता स्थूलतः अस्य सूत्रस्य व्याख्यानं विहितम् काशिकावृत्तिकाराः अत्र अभिप्रयन्ति उकास्रदित्यत्र ङीपः वारणाय धातोर्गितः प्रतिषेधः इति वचनं ते अङ्गीकुर्वन्ति प्राची इत्यादौ प्रकृतवार्तिकनिषेधाय ऐञ्चतेश्चोपसङ्ख्यानम् इति वदन्ति अत्र किञ्चित् जागृते विलोकनीयम् उकास्रत् इत्यत्र ङी प्रत्ययः प्राप्नोति यथा पूर्वमुक्तं किल भवन्ति पचन्ति इत्यादिषु यथा ङी प्रत्ययः उगित्वात्
एवम् अत्रापि प्राप्नोति उकास्र इत्यत्रापि उगित्वं वर्तते धातोः अतः तद्वारणाय धातोर्गितः प्रतिषेधः इति वचनं तैः अङ्गीकृतं। तर्हि प्रश्नः आयाति भोः उकास्रद् इत्यत्र ङीपः वारणार्थं धातोर्गितः प्रतिषेधः इत्युक्तं तर्हि प्राची प्रतीचि इत्यत्र कथं तत्रापि ऐञ्च धातुः वर्तते तत्र ङी प्रत्ययः इष्टः तत्र कथम् अयं प्रतिषेधः स्यात् चेत् ङीब् न स्यात् इति चेत् प्राची प्रतीचि इत्यादौ तु प्रकृतवार्तिकस्य निषेधाय नाम धातोर्गितः प्रतिषेधः इति वार्तिकस्य निषेधाय ऐञ्चतेश्चोपसङ्ख्यानम् इति पुनः वचनं ते अङ्गीकुर्वन्ति। ऐञ्च धातोस्तु ङी प्रत्ययः प्रवर्तते प्राची प्रतीचि इत्येवं रीत्या काशिकाकाराणां प्रक्रिया। अत्र न्यासकाराः वदन्ति ऐञ्चतयश्चोपसङ्ख्यानं ङीपः प्रतिपादनं कर्तव्यम् इत्यर्थः न ऐञ्च धातोः उपसङ्ख्यानं नाम ङी प्रत्ययस्य प्रतिपादनं कर्तव्यम् इत्यर्थः। न्यासकाराणाम् एष स्वभावः ते सर्वदापि सूत्रकाराणां मतमेव समर्थयन्ति अतः नूतनं वार्तिकम् अनावश्यकं किमिति ऐञ्चतेश्चोपसङ्ख्यानम् इति काशिकावृत्तिकारैः यद्वचनं तत् अनावश्यकं ङी प्रतिपाद्यते कथम् इत्युक्ते पादोऽन्यतरस्याम् इति सूत्रम् अस्मिन् सूत्रे अन्यतरस्याम् इति योगविभागः क्रियते तत्र अन्यतरस्याम् इत्यत्र व्यवस्थितविभाषा समाश्रियते तेन प्रातिपदिकात् उगिदन्तात् धातूगिदन्तात् ऐञ्चतेश्च नित्यं ङीप् अन्येभ्यो न इत्यर्थायते। नाम अन्यतरस्यानु विकल्पः विकल्पः इत्युक्ते यथा रूपद्वयं विकल्पः तद्रीत्यात्र नास्ति व्यवस्थितविभाषा इत्युक्ते बहुलग्रहणस्य यावत् बलं वर्तते यावती शक्तिः वर्तते तादृशी शक्तिः अन्यतरस्याम् इत्यत्र भवति व्यवस्थितविभाषा इति। तथा च पादोऽन्यतरस्याम् इति सूत्रे अन्यतरस्य योगविभागेन व्यवस्थितविभाषायाः आश्रयणेन अयमर्थो लभ्यते उगिदन्तात् प्रातिपदिकात् नित्यं ङी भवति एवं धातूगिदन्तात् ऐञ्चतेश्च नित्यं ङी एतावता किं जातं भवन्ति पचन्ति इत्यादिष्वपि ङी प्रत्ययः सिद्ध्यति प्राची प्रतीचि इत्यत्रापि ङी प्रत्ययः सिद्ध्यति इति हेतोः अन्येभ्यस्तु अयं ङी प्रत्ययः नास्ति इत्येवं रीत्या व्याख्यां कुर्वन्ति न्यासकाराः। एवं स्थिते नागेशोपाध्यायः अत्र कथं व्याचक्षते इति किञ्चित् परिशीलयामः। उगितश्च उगिच्छब्देन प्रातिपदिकस्य विशेषणात् तदन्तविधिः प्रत्ययविधाविति निषेधस्तु न उगिद्वर्णग्रहणवर्जम् इत्युक्ते तदाह उगिदन्तात् इति। अधिकृतस्य प्रातिपदिकस्य विशेषणम् उगितः इति येन विधिरिति तदन्तविधिः समासप्रत्ययधो प्रतिषेधस्तु न उगिद्वर्णग्रहणवर्जम् उगिद्विषये तदन्तविधेः पुनः प्रसवात्। अत्र आशयः सुस्पष्टः अस्ति अथापि पुनरेकवारं पश्यामः। उगितश्च इत्यत्र पूर्वमुक्तम् उकु इतु यस्मिन् तत् उगित् इति। अत्र उगिच्छब्देन प्रातिपदिकस्य विशेषणात् ज्ञाप्रातिपदिकात् इति सूत्रम् अत्र अधिक्रियते इत्युक्तम्। उगितः इति पञ्चम्यन्तं प्रातिपदिकात् इत्यपि पञ्चम्यन्तं प्रातिपदिकात् इति विशेष्यं तस्य विशेषणं भवति उगितः इति। तेन येन विधिस्तदन्तस्य इति सूत्रानुसारेण विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य तेन उगिदन्तात् प्रातिपदिकात् इत्यर्थः लभ्यते इति। भोः अत्र येन विधिस्तदन्तसूत्रेण कथं तदन्तविधिः वक्तुं शक्यते कुतः इत्युक्ते
यद्यपि तेन सूत्रेण तदन्तविधिरुक्तः किन्तु समासप्रत्ययविधौ प्रतिषेधः इति वचनं वर्तते। नाम समासविधायकसूत्रे एवं प्रत्ययविधायकसूत्रे च, सूत्रे इत्युक्ते वार्तिके वा कदाचित्, समासविधायके प्रत्ययविधायके च तदन्तग्रहणं नास्ति इति तद् वचनस्य अर्थः। प्रकृते उगितश्च इति सूत्रं वर्तते, प्रत्ययविधिः अत्र वर्तते, तथा च प्रत्ययविधौ निषेधात् कथं तदन्तविधिः लभ्यते इति शङ्का न कार्या। कुतः इत्युक्ते तदनन्तरं वचनं वर्तते उगिद्वर्णग्रहणवर्जम्। उगिद्विषये तु प्रत्ययविधौ प्रतिषेधः इति निषेधो न प्रवर्तते। एवं वर्णग्रहणं यत्र वर्तते, वर्णग्रहणं यत्र नाम यत्र उगिद्ग्रहणं यत्र च वर्णग्रहणं तद्वर्ज्यं नाम तद्वर्जयित्वा अन्यत्र प्रत्ययविधौ प्रतिषेधः इति। प्रकृते उगितश्च इत्यत्र तु उगित्वं वर्तते इति हेतोः समासप्रत्ययविधौ प्रतिषेधः इति निषेधो नास्ति। निषेधस्य अभावे अवश्यं तत्र तदन्तविधिर्भवत्येव। एतावता किं जातं, येन विधिस्तदन्तस्य इति सूत्रेण हि तस्य तदन्तविधेर्निषेधः उक्तः समासप्रत्ययविधौ प्रतिषेधः इति। तस्य पुनः निषेधः भवति उगिद्वर्णग्रहणम् इति पुनः प्रतिप्रसवः इत्यर्थः। नाम तदन्तविधेः पुनः प्रसवः, प्रतिप्रसवः। तदाह एतत्सर्वं मनसि निधाय उक्तं सिद्धान्तकौमुद्यां दीक्षितमहाशयेन किमुक्तम्, उगिदन्तात् इति उक्तम् इति। एवं स्थिते तदेव उक्तम्, अधिकृतस्य प्रातिपदिकस्य विशेषणं विगितः इति येन विधिर्तदन्तविधिः समासप्रत्ययविधौ प्रतिषेधस्तु न उगिद्वर्णग्रहणवर्जमिति उगिद्विषये तदन्तविधेः पुनः प्रसवात् इति नागेशोपाध्यायानाम् आशयः। एतावता यः आशयः वृत्तिकाराणां यश्च आशयः न्यासकाराणां सः आशयः अत्र नास्ति, किन्तु दीक्षितमहाशयानां यः आशयः वर्तते स एव आशयः नागेशोपाध्यायैरपि अनुसर्यते। अत्र शेखरकाराः भवन्ति इति व्यपदेशवद्भावो अप्रातिपदिकेन इति निषेधस्तु सूत्रोपात्त अन्तादिशब्दविषय एव इति भावः। भवतु इति उगितः प्रातिपदिकस्यापि सत्वात् प्रत्ययमात्रग्रहणाभावेन प्रत्ययग्रहणीति परिभाषायाः अप्रवृत्त्या निर्यवमति इत्यादौ न दोषः। ऐञ्चते स्त्विति नलोपिनः ऐञ्चतेरित्यर्थः, नियमोऽपि नलोप्यैञ्चति विषय एव इति निरूपितम् इति। नाम सिद्धान्तकौमुद्यां भवन्ति पचन्ति इत्युदाहरणद्वयं दत्तं, तत्र तद्विषये इदानीं विचारः क्रियते। अत्र प्रश्नः, येन विधिस्तदन्तस्य इति सूत्रे स्वस्य च रूपस्य इत्यपि अर्थः वर्णितः। विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य इति। व्यपदेशिवद्भावलब्धार्थ अनुवादकः अयमर्थः। नाम व्यपदेशवदेकस्मिन् इति नियमस्य यः अर्थः वर्तते तदर्थस्यैव अनुवादकः अयमर्थः भवति स्वस्य च रूपस्य इति। प्रातिपदिके सः निषिद्धः कथम् इति चेत् अत्र प्रसङ्गात् किञ्चित् विवरणं दीयते। व्यपदेशोद्भावविषये कर्तूक्तादिसूत्रान्तात् ठक् इति तद्धितप्रकरणे ठक् प्रत्ययविधायकं सूत्रमिदं। नाम कर्तुविशेषवाचकात् उक्तविशेषवाचकात् सूत्रान्तात् प्रातिपदिकाच्च अधीते वेदवा इत्यर्थे ठक् प्रत्ययो भवति। नाम तदधीते तद्वेद इत्यधिकारे इदं सूत्रम्। यथा साङ्ग्रहसूत्रिकः इति। नाम सङ्ग्रहसूत्रम् अधीते सङ्ग्रहसूत्रं वेद इत्यर्थे अनेन सूत्रेण
कर्तूक्तादि सूत्रान्तात् ठक् नाम अत्र संग्रहसूत्र इति प्रातिपदिके सूत्रशब्दः अन्ते वर्तते इति हेतोः अनेन सूत्रेण ठक् प्रत्ययः ककारस्य इत्संज्ञा तेन किति च इति सूत्रेण आदिवृद्धिः सांग्रहसूत्र ठ ठस्येक इति सूत्रेण एकादेशे सांग्रहसूत्र इक यचुभम् इति सूत्रेण भसंज्ञाम् आश्रित्य यस्य इति सूत्रेण अकारस्य अन्त्यस्य प्रातिपदिके अन्त्यस्य अकारस्य लोपे सांग्रहसूत्र इक सांग्रहसूत्रिका सुपिर्तसर्गे च सांग्रहसूत्रिकः इति किञ्चित् पार्श्वे स्थापयामः नाम कर्तूक्तादि सूत्रान्तात् ठक् इति सूत्रार्थविचारः कृतः एवं तदस्मिन् अधिकमिति दशान्तात् डः इति सूत्रम् नाम तत् प्रथमा विभक्त्यन्तात् अस्मिन् अधिकम् इत्यर्थे दशान्तात् नाम दशान्तं यत् प्रातिपदिकं नाम दश इति शब्दान्तं यत् प्रातिपदिकं तस्मात् प्रातिपदिकात् ड इति प्रत्ययः भवति इति सूत्रकारणमाशयः तत्र भाष्यकारैः उक्तं शतसहस्रयोरेव इति उदाहरणार्थम् एकादश कार्षापणाः अधिकाः अस्मिन् शते एकादशं कार्षापणम् इति अत्र एकादश इति यत् प्रातिपदिकं दशन् शब्दान्तः अत्र वर्तते इदं प्रातिपदिकम् एतावता एकादश प्रथमविभक्त्यन्तं कार्षापणाः अधिकाः यस्मिन् शते तस्य शतस्य एकादशं कार्षापणम् इति पश्यन्तु शतशब्दः अत्र न श्रूयते प्रसङ्गादिदं ज्ञातव्यम् एकादशं कार्षापणमित्युक्ते कदाचित् एकादश कार्षापणाः अधिकाः अस्मिन् शते इत्यपि स्यात् अथवा एकादश कार्षापणाः अधिकाः अस्मिन् सहस्रे इत्यपि स्यात् तत्र प्रसङ्गात् ज्ञातव्यं किमिदं शतं वा सहस्रं वा इति प्रसङ्गात् विज्ञेयं भवति इति द्वितीयं सूत्रमिदं तृतीयं सूत्रं भवति एकगोपूर्वा ठै नित्यम् इति मत्वर्थे अयं ठै प्रत्ययः विधीयते यथा एकशतम् अस्य अस्ति इति ऐकशतिकः एवं गोशतम् अस्य अस्ति इति गौशतिकः इति अत्र किं जातम् एकशत इति शब्दे एका इति पूर्वं वर्तते एवं गोशत इत्यत्र गोशब्दः पूर्वं वर्तते अतः इदानीं सूत्रं पश्यन्तु एक गो पूर्वात् नाम एकश्च गौश्च एकगावौ एकगावौ पूर्वौ यस्मिन् तत् एकगो पूर्वं नाम यत्र एकशब्दः पूर्वं वर्तते यस्मिन् प्रातिपदिके अथवा गोशब्दः यस्मिन् प्रातिपदिके पूर्वं वर्तते तत्र ठै प्रत्ययः भवति कस्मिन् अर्थे इत्युक्ते मत्वर्थे नाम अस्य अस्ति अस्मिन् अस्ति अत एव एकशतम् अस्य अस्ति इत्यर्थे एकशत इत्यस्मात् प्रातिपदिकात् अनेन सूत्रेण ठै प्रत्यये कृते ञकारस्य सम्बन्धलोपे आदिवृद्धौ ठस्य स्थाने एकादेशे ऐकशतिकः एवं गोशतम् अस्य अस्ति इत्यस्मिन् अर्थे ठै प्रत्यये ञकारस्य सम्बन्धलोपे आदिवृद्धौ ठस्थाने एकादेशे च गौशतिकः नाम कश्चन स्वामी एकशतं यस्य पुरुषस्य वर्तते सः ऐकशतिकः गोशतं यस्य पुरुषस्य वर्तते सः गौशतिकः इति इदानीं पुनरपि एकवारं पश्यामः सूत्रत्रयस्य प्रस्तावना अत्र कृता कर्तूक्तादिसूत्रान्तात् ठक् तदस्मिन् अधिकमिदशान्तात् डः एकगोपूर्वा ठै नित्यम् कुतः एतेषां सूत्राणां प्रस्तावना अत्र कृता इति चेत् सूत्रान्ताद्विहितः ठै व्यपदेशवद्भावेन केवलसूत्रादपि स्यात् दशान्ताद्विहितः ड प्रत्ययः केवलात् दशन् शब्दादपि स्यात् एकपूर्वात् गोपूर्वाच् विहितः ठै
केवल एकशब्दात् केवल गोशब्दात् स्यात् इति शङ्का कृता। नाम वैयाकरणानां कश्चन नियमः अस्ति व्यपदेशवदेकस्मिन् इति। एकस्मिन्नपि मुख्यव्यवहारवत् व्यवहारः भवति तदर्थः। नाम असहायेपि ससहायेव कार्यं प्रवर्तते इति। इदानीं सूत्रत्रयं पुनः क्रमेण पश्यामः। कर्तूक्तादिसूत्रान्तात् ठक् इति सूत्रेण यः ठक् प्रत्ययः विहितः, अयं ठक् प्रत्ययः व्यपदेशवद्भावेन केवलसूत्रशब्दादपि कुतो न, यतोहि व्यपदेशवदेकस्मिन् इति वर्तते। नाम संग्रहसूत्रा इति समुदायाद् यथा भवति, केवलसूत्रशब्देपि नाम तत्र समुदायधर्मं समारोप्य ठक् प्रत्ययः कुतो न। एवं तदस्मिन् अधिगमित दशान्ताड्डः इत्यत्र एकादश कार्षापणाः अधिकाः यस्मिन् शते एकादश कार्षापणाः इत्युक्तं। नाम एकादश इति शब्दः दशन् शब्दान्तः वर्तते। तर्हि केवलं दशन् शब्देपि अयं प्रत्ययः ड इति प्रत्ययः कुतो न। एवमेव एकगोपूर्वा ठै नित्यम् इति सूत्रेण यः ठै प्रत्ययः वितः सः केवलम् एकशब्दात् केवलं गोशब्दात् च कुतो न भवति शङ्का कृता। तदानीं समाधानमुक्तं सत्यं भवदुक्तं, किन्तु व्यपदेशवदेकस्मिन् इति परिभाषायाः अपवादभूता काचन परिभाषा वर्तते। कथं व्यपदेशवद्भावो अप्रातिपदिकेन, नाम यत्र सूत्रे प्रातिपदिकस्य उच्चारणं न भवति तत्रैव व्यपदेशवद्भावः इति। प्रकृते किं जातं? कर्तूक्तादिसूत्रान्तात् ठक् इति सूत्रे सूत्रशब्दः उच्चारितः। तदस्मिन् अधिगमित दशान्ताड्डः इति सूत्रे दशन् शब्दः उच्चारितः। एकगोपूर्वात् ठै नित्यम् इत्यत्र गोशब्द उच्चारितः इति हेतोः। अतः अत्र तु व्यपदेशवद्भावो अप्रातिपदिकेन निषेधात् व्यपदेशवद्भावः नास्ति। तेन केवलसूत्रा शब्दात् ठै प्रत्ययः न भवति, केवलदशन् शब्दात् ड प्रत्ययः न भवति, केवलम् एकशब्दात् गोशब्दाद् वा ठै प्रत्ययः न भवति इति एते दोषाः वारिताः। इदानीं प्रकृते कः विषयः इत्युक्ते उगितश्च इति ङि अतिभवति इति तदन्ते एव स्यात्। कुतः इत्युक्ते व्यपदेशवद्भावः नास्ति, अत्रापि उगितश्च इति सूत्रे उगित् इति प्रातिपदिकस्य ग्रहणं वर्तते। अतः व्यपदेशवद्भावो अप्रातिपदिकेन इत्युक्तत्वात् नाम उगिदन्तान्तं यद्भवति नाम अतिभवत् तत्रैव ङि प्रत्ययः स्यात्। केवलं भवति इत्यत्र न स्यात्। केवले भवति इत्यत्र कथं ङि इति प्रश्नः कृतः। तदानीं सूत्रोपात्त अन्ताद्विषये एव निषेधः। तेन भोः उगितश्च इत्यत्र तत्र प्रातिपदिकं किमपि निर्दिष्टं। तत्र तु कुत्र कर्तूक्तान् सूत्रान् ठक् इत्यत्र सूत्रशब्दः यथा उच्चारितः, तदस्मिन् अधिक दशान्तड्डः इत्यत्र दशन् शब्दः यथा उच्चारितः, तद्रीत्या प्रकृते उगितस्य सूत्र प्रातिपदिकं नोच्चारितमिति हेतोः अत्र व्यपदेशवद्भाव प्रातिपदिक निषेधः नास्ति। यदा निषेधः नास्ति अतिभवति इत्यत्र यथा ङि प्रत्ययः केवलं भवति इत्यत्रापि व्यपदेशवद्भावेन उगित्वं समाश्रित्य ङि प्रत्ययः भवत्येव इति अयं दोषः वारितः। अत्र प्रसङ्गात् किञ्चित् महाभाष्यग्रन्थं परिशीलयामः। उगितश्च इति सूत्रे भाष्ये कथमिदं विज्ञायते उगितः प्रातिपदिकात् इति उगिदन्तात् इति किञ्चातः नाम अतः प्रश्नात् किं विवक्षितं तव इति चेत् यदि विज्ञायते उगितः इति सिद्धं भवति महति इति, अतिभवति अतिमहति इति न सिद्ध्यति इति। इदानीम् एकवारं समन्वयं कुर्मः। भोः विगतश्च इत्यत्र उगित् यत् प्रातिपदिकं
तस्मात् ङी प्रत्ययः भवति इति वा अथवा उगिदन्तं यत् प्रातिपदिकं तस्मात् ङी प्रत्ययः भवति इति वा इति चेत् किं च अतः नाम अस्मात् प्रश्नात् किं विवक्षितम् इति चेत् स पृच्छति यदि विज्ञायते उगितः नाम उगित् प्रातिपदिकादि तर्हि भवति महति इतर भवत् शब्दात् महत् शब्दात् च किं सिद्ध्यति किन्तु अतिभवत् शब्दात् अतिमहत् शब्दात् च न सिद्ध्यति कुतः भोः कुतः न सिद्ध्यति तदन्तविधिना भविष्यति इति चेत् ग्रहणवता प्रातिपदिकेन तदन्तविधिः प्रतिषिध्यते ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इत्युक्तम् अतः भवत् महत् इत्यत्रैव ङी प्रत्यये भवति महति इति स्यात् अतिभवत् अतिमः इत्यत्र न स्यादेव इति केवलम् उगितः प्रातिपदिकात् इत्युक्ते अयं दोषः भवतु अथ विज्ञायते उगिदन्तात् प्रातिपदिकात् इति भवतु एवं वदामः इत्युक्ते अतिभवति अतिमहति इति तदन्ते सिद्ध्यति केवले भवति महति इत्यत्र न सिद्ध्यति व्यपदेशवद्भाविनः भविष्यति इति चेत् व्यपदेशवद्भावो अप्रातिपदिकेन अत्र व्यपदेशवद्भावः नास्ति कुतः इत्युक्ते प्रातिपदिकस्य ग्रहणं वर्तते इति हेतोः अत्र व्यपदेशवद्भाव अभावे अतिभवत् अतिमहत् इति उगिदन्ते एव स्यात् केवलम् उगित् प्रातिपदिकं यत्र तत्र तु न स्यात् इत्येवं रीत्या द्वेधा अपि दोषः प्रदर्शितः केवलम् उगित्यत् प्रातिपदिकं तस्मात् ङी इत्युक्तेपि दोषः उगिदन्तं यत् प्रातिपदिकं तस्मात् ङी इत्युक्तेपि दोषः इति द्वेधा दोषः प्रदर्शितः एतावत् प्रष्टुः शङ्का अवशिष्टा कथमिदानीम् अर्थः वक्तव्यः इति अत्र भाष्यकाराः वदन्ति यथेच्छसि तथास्तु भवान् कथमभिप्रेति उगित् यत् प्रातिपदिकं तस्मात् इति वा उगिदन्तं यत् प्रातिपदिकं तस्मात् ङीबिति वा यथा इच्छसि तथा अस्तु अस्तु तावत् उगितः प्रातिपदिकात् इति तर्हि उगित् प्रातिपदिकम् इत्युक्ते केवलं भवति महति इत्यत्र स्यात् कथम् अतिभवति अतिमहति इति चेत् तदन्तविधिना भविष्यति इति ननु चोक्तं ग्रहणवता प्रातिपदिकेन तदन्तविधिः प्रतिषिध्यते इत्युक्ते नैतत् प्रातिपदिकग्रहणं प्रातिपदिकाप्रातिपदिकयोरेतद्ग्रहणम् अत्र उगित्वम् इति यो धर्मः अयं धर्मः प्रातिपदिकेऽप्यस्ति धातावप्यस्ति प्रत्ययेऽप्यस्ति इति हेतोः यत्र नैतत् प्रातिपदिकग्रहणं कुतः प्रातिपदिक अप्रातिपदिकयोः एतत् नाम उगित्वम् इति धर्मः केवलं प्रातिपदिके एव नास्ति ग्रहणवता प्रातिपदिकेन तदन्तविधिना परिभाषा कुत्र प्रवर्तते इत्युक्ते यो धर्मः केवलं प्रातिपदिके एव वर्तते तत्र इदानीम् उगित्वरूपो धर्मः प्रातिपदिकेऽप्यस्ति धातावप्यस्ति एवं प्रत्ययेऽप्यस्ति इति हेतोः तस्याः परिभाषायाः अत्र न प्रसङ्गः यदा प्रसङ्गः नास्ति तर्हि भवति एवं महति इत्यत्रैव अतिभवति अतिमः इत्यत्रापि सिद्ध्यत्येव ङी प्रत्ययः अतो न दोषः अथवा पुनरस्तु उगिदन्तात् प्रातिपदिकात् नो चेत् भवन्तः एवमपि स्वीकर्तुं प्रभवन्ति कथं तदन्तविधिग्रहणम् आश्रित्य उगिदन्तात् प्रातिपदिकात् सत्यं भोः तर्हि उगिदन्तं प्रातिपदिकमित्युक्ते अतिभवति अतिमहति इत्यत्र स्यात् कथं भवति महति इत्यत्र इत्युक्ते व्यपदेशवद्भावेन भविष्यति ननु चोक्तं व्यपदेशवद्भावो अप्रातिपदिकेन इति नैतत् प्रातिपदिकग्रहणं प्रातिपदिक अप्रातिपदिकयोरेतद्ग्रहणम् अत्रापि पूर्वोक्तमेव समाधानम् इदं व्यपदेशवद्भावो अप्रातिपदिकेन इति परिभाषा अपि कुत्र प्रवर्तते इत्युक्ते यो धर्मः प्रातिपदिकमात्रनिष्ठः तत्रैव इदानीं प्रातिपदिक अप्रातिपदिकयोः एतद्ग्रहणम् अनया रीत्या अत्र सूत्रे इदं परिभाषाद्वयं न प्रवर्तते यदा न प्रवर्तते तर्हि भवति इत्यत्र केवलं भवत् शब्दादपि ङी प्रत्ययो भवति एवम् उगिदन्तम् इत्युक्ते अतिभवत् इत्यत्रापि ङी प्रत्ययः सिद्ध्यति इति हेतोः नास्ति कश्चन दोषः इति अत्र नागेशोपाध्यायः व्यपदेशवद्भावो अप्रातिपदिकेन इति परिभाषा व्याख्याने नागेशोपाध्यायः परिभाषयन्तु शेखरे एवं रीत्या वदन्ति इयञ्च
प्रातिपदिकग्रहणे एव इयञ्च इत्युक्ते व्यपदेशवद्भावो प्रातिपदिकेन इति परिभाषा प्रातिपदिकग्रहणे एव न तु प्रातिपदिक अप्रातिपदिकग्रहणे तेन उगितश्च इत्यत्र न दोषः इति तत्रैव भाष्ये स्पष्टम् इयम् इत्युक्ते व्यपदेशवद्भावो अप्रातिपदिकेन परिभाषा ग्रहणवता च इति परिभाषा नाम ग्रहणवता प्रातिपदिकेन तद्दुर् नास्ति इति परिभाषा च प्रत्ययविधि विषयैव इत्येतत् असमासे निष्कादिभ्ये इति सूत्रे भाष्यकयटयोः स्पष्टम् तेन अहन् इत्यादेः परमाहन् शब्दे केवल अहन् शब्दे च प्रवृत्तिः इत्यन्यत्र विस्तरः इत्येवं रीत्या ये उगितश्च इत्येतत् सूत्रसम्बद्धतया यत् परिभाषाद्वयं प्रस्तुतं तद्विषये नागेशोपाध्यायैः परिभाषेन्द्रशेखरेऽपि तत्र विवरणं दत्तं वर्तते। एवं स्थिते निर्यवमति इत्यत्र ङी प्रत्ययः इष्टः किन्तु न प्राप्नोति इति शङ्का अस्याः शङ्कायाः परिहारः। अत्र प्रश्नः यवाः अस्य सन्ति इत्यस्मिन् अर्थे यवशब्दात् तदस्यास्त्यस्मिन् इति मतु सूत्रेण मतु प्रत्यये कृते यवमत् प्रथमविभक्ते वचने यवमान् इति ततः निष्क्रान्ता इत्युक्ते यवमान् यः पुरुषः तस्मात् पुरुषात् निष्क्रान्ता काचन स्त्री इत्यस्मिन् अर्थे निर्यवमति इत्यत्र ङी प्रत्ययः इष्टः। अत्र कथम् इत्युक्ते निरादयः क्रान्ताद्यर्थे पञ्चम्या इति वार्तिकेन अत्र प्रादिसमासः क्रियते तेन निर्यवमत् इति प्रातिपदिकं समासः नाम प्रादिसमासः तस्मात् ङी प्रत्ययः इष्टः किन्तु यवमत् इति शब्दः उगित् भवति चेदपि निर्यवमत् इति समुदायः यः वर्तते अस्य उगित्वाभावात् ङी प्रत्ययः न प्राप्नोति। अमहत्पूर्वग्रहेण तदन्तविदरि यद्यपि ज्ञापितः कथं न भवति भोः यवमत् शब्दात् भवति इत्युक्ते अमहत्पूर्वग्रहणेन नाम शूद्रा च अमहत्पूर्वा जाति इति वार्तिके अमहत्पूर्वग्रहण तदन्तविदरि ज्ञापितः तेन किं भवति यवमत् इति शब्दात् यथा निर्यवम् इत्यत्र भवत्येव इति चेत् प्रत्ययग्रहणपरिभाषया समुदायस्य उगिदन्तत्वाभावात् ङीप् न स्यात् प्रत्ययग्रहणे यस्मात् सविधा तदादे सदन्तस्य च ग्रहणम् इति परिभाषा। प्रत्ययग्रहणे इत्युक्ते मतुप्रत्ययस्य ग्रहणे यस्मात् सवितः इत्युक्ते यव इत्यस्मात् तदादि तदन्तं यवमत् इति मधुबन्तं यद्भवति तदेव उगिदन्तं भवति न तु निर्यवमत् तथा च अत्र ङी प्रत्ययः न प्राप्नोति इति शङ्का। समाधानम् उच्यते भोः प्रत्ययग्रहणपरिभाषायाः आश्रयेणे किल अत्र दोषः भवता प्रदर्शितः किन्तु प्रत्ययग्रहणपरिभाषा अत्र न प्रवर्तते। कुतः इत्युक्ते प्रत्ययमात्रविषये सा परिभाषा प्रत्ययग्रहणपरिभाषा कुत्र प्रवर्तते प्रत्ययमात्रग्रहणविषयिणी उगित्वम् इति यो धर्मः प्रत्ययेऽप्यस्ति प्रातिपदिकेऽप्यस्ति धातौ च अस्ति इति हेतोः यथा पूर्वमुक्तं प्रातिपदिकत्वमिति उगिदपि प्रातिपदिकं भवति धातुरपि प्रत्यद्रि इत्यत्रापि तत्र उगित्वरूपो धर्मः प्रत्ययेऽपि प्रातिपदिकेऽपि धातौ च वर्तते हेतोः प्रत्ययग्रहणपरिभाषा अत्र न प्रवर्तते। यदा न प्रवर्तते यवमत् प्रातिपदिके यथा ङी प्रत्ययः भवति निर्यवमत् इत्यन्तेऽपि ङी प्रत्ययः प्रवर्तते हेतोः नास्ति अत्र कश्चन दोषः। एवं स्थिते उखासृत् यद्यपि लघुव्याख्याने उखासृ इत्यत्र प्रक्रिया उक्ता एव अत्र शेखरकारीत्या किञ्चित् विवरीयते। उखा नाम ओदनादिपचनपात्रम् उख यथा अमरकोशे पिठरस्थाल्युखा कुण्डं पिठरः स्थाली उखा कुण्डम् इति चत्वारः पर्यायः। ततः इत्युक्ते ओदनादिपचनपात्रं यद्वर्तते ततः स्रंसते तस्मात् पात्रात् इत्यर्थे उखा उपदपूर्वका स्रंस धातुः क्विप् च इति सूत्रेण क्विप् प्रत्यये अनिदितामृता सूत्रेण नकारस्य लोपे प्रातिपदिकम् उगित् इति हेतोः ङी प्रत्ययः प्राप्तः किन्तु
उगितचां सर्वनामस्थन धातोरिति सूत्र तत्र धातोश्चेद् उगित्कार्यं तर्हि ऐञ्चतेरेव इति नियमेन नुमि सिद्धे अंचग्रहणं नियमाय भवति। धातोश्चेद् उगित्कार्यं तर्हि ऐञ्चतेरेव यथा प्राची प्रतीचि उकास्रद् इत्यत्र ऐञ्च धातोरभावात् ङी प्रत्ययः न भवति इति तत्र उक्तम्। किन्तु पूजायां नाञ्चेः पूजायाम् इति निषेधन नलोपः तत्र न प्रवर्तते इति हेतोः तत्र ङी प्रत्ययः न भवति प्राक् प्रत्यक्। नाम अत्र कथमुक्तं धातोश्चेद् उगित्कार्यं तर्हि ऐञ्चतेरेव इति। ऐञ्च धातोः अर्थद्वयं वर्तते। कथम् इत्युक्ते गति पूजनयोः इति धातुः। अत्र नाञ्चेः पूजायाम् इति निषेधः वर्तते हेतोः नाम नलोपः तत्र न प्रवर्तते। यत्र नलोपः प्रवर्तते तत्रैव ङीप्। नलोपस्य प्रवृत्तिः यत्र नास्ति तत्र ङीप् न प्राक् प्रत्यक् इत्येव तत्र भवति। अनया रीत्या अस्मिन् पाठे उगितश्च इति सूत्रस्य लघुव्याख्यानम्। एतत् सूत्रविषये काशिकावर्तिकाराणां न्यासकाराणां च आशयः तत्र शेखरकाराणाम् आशयः व्यपदेशवद्भावो अप्रातिपदिकेन ग्रहणवता प्रातिकेन तदन्तरनास्ति इति परिभाषाद्वयस्य अत्र न प्रसङ्गः। अत्र भाष्यप्रामाण्यं प्रसङ्गात् परिभाषेन्दुशेखरस्थपङ्क्तीनाम् उद्धरणं निर्यवमति इत्यत्र ङी प्रत्ययः न प्राप्नोति इति शङ्का। अस्याः शङ्कायाः परिहारः अन्ते उकासर इत्यत्र ङी प्रत्ययस्य वारणम् इत्येवमाद्याः अंशाः अस्मिन् पाठे विस्तरेण चर्चिताः इति शम्।